ओम श्री गणेशाय नमः। श्री उमामहेश्वर स्तोत्र। नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुर्धराभ्यां नगेन्द्रकन्या वृषकेतनाभ्यां नमो नमः शंकर पार्वतीभ्यां नमः शिवाभ्यां सरस्वतो स्वाभ्यां नमस्कृताभीष्टवरप्रदाभ्यां नारायणेनार्चितपादुकाभ्यां नमो नमः शंकर पार्वतीभ्यां नमः शिवाभ्यां वृषवाहनाभ्यां विरञ्चि विष्णुवीन्द्र सुपूजिताभ्यां विभूतिपाटिर्विलेपनाभ्यां नमो नमः शंकर पार्वतीभ्यां नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्यां जयविग्रहभ्यां जम्भारमुख्यैर्भिवन्दिताभ्यां नमो नमः शंकर पार्वतीभ्यां नमः शिवाभ्यां परमोषधाभ्यां पञ्चाक्षरी पञ्चरञ्जिताभ्यां प्रपञ्चसृष्टिस्थिति संहृताभ्यां नमो नमः शंकर पार्वतीभ्यां नमः शिवाभ्यामतिसुन्दराभ्याम् अत्यन्तमासक्तहृदम्बुजाभ्याम् अशेषलोकैकहितङ्कराभ्यां नमो नमः शंकर पार्वतीभ्यां नमः शिवाभ्यां कलिनाशनाभ्यां कङ्कालकल्याणवपुर्धराभ्यां कैलासशैलस्थितदेवताभ्यां नमो नमः शंकर पार्वतीभ्यां नमः शिवाभ्यां शुभापहाभ्याम् अशेषलोकैकविशेषिताभ्याम् अकुण्ठिताभ्यां स्मृतिसम्भृताभ्यां नमो नमः शंकर पार्वतीभ्यां नमः शिवाभ्यां रथवाहनाभ्यां रवीन्दुवैष्णवानर्लोचनाभ्यां राकाशशाङ्कभमुखाम्बुजाभ्यां नमो नमः शंकर पार्वतीभ्यां नमः शिवाभ्यां जटिलनन्धराभ्यां जरामृतभ्यां च विर्विजिताभ्यां जनार्दनोब्जोक्तभवपूजिताभ्यां नमो नमः शंकर पार्वतीभ्यां नमः शिवाभ्यां विस्मेक्षणाभ्यां बिलवच्छदां मलितां शोभावती शान्तवतीश्वराभ्यां नमो नमः शंकर पार्वतीभ्यां नमः शिवाभ्यां पशुपालकाभ्यां जगत्त्रियरक्षणबद्धहृदभ्यां समस्तदेवतासुरपूजिताभ्यां नमो नमः शंकर पार्वतीभ्यां स्तोत्रं त्रिसन्ध्यं शिवपार्वतीभ्यां भक्त्या पठेद्वादशकं नरो यः स सर्वसौभाग्यफलानि भुङ्क्ते क्षदायुरान्ते शिवलोकमेति। इति श्रीशङ्कराचार्यकृत उमामहेश्वर स्तोत्रम्। आद्य गुरु शंकराचार्य रचित उमामहेश्वर स्तोत्र। श्री महामृत्युञ्जय स्तोत्रम्। विनियोगः। ॐ अस्य श्रीमहामृत्युञ्जय स्तोत्रमन्त्रस्य श्रीमार्कण्डेय ऋषिः, अनुष्टुप् छन्दः, श्रीमृत्युञ्जयो देवता, गौरी शक्तिः। मम सर्वारिष्ट समस्त मृत्यु शान्त्यर्थं सकलेश्वर प्राप्त्यर्थं जपे विनियोगः। अथ ध्यानम्। चन्द्रार्काग्निविलोचनं स्मितमुखं पद्मद्वयान्तस्थितं मुद्रापाशमृगाक्षसत्रविलसत्पाणिं हिमांशुप्रभम् कोटीन्दुप्रगलत्सुधाप्लुततमुं हारिदिभूष्वजलं कान्तं विश्वविमोहनं पशुपतिं मृत्युञ्जयं भावयेत्। ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठं उमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। देवदेवं जगन्नाथं। देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। द्रक्षं चतुर्भुजं शान्तं जटामकुटधारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। भस्मोदधूलितसर्वाङ्ग नागाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनन्तं व्ययं शान्तम् अक्षमालाधरं हरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। आनन्दं परं नित्यं कैवल्यपददायिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अर्धनारीश्वरं देवं पार्वती प्राणनायकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। प्रलयस्थितिकर्तारमादिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गङ्गाधरं शशिधरं शङ्करं शूलपाणिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्तं कैवल्यपदगामिनी नमामि शिरसा देवं किं नो मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। कल्पायुर्देहि मे पुण्यं यावदायुर्रोगतां नमामि शिरसा देवं किं नो मृत्युः करिष्यति। शिवसेनां महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। उत्पत्तिस्थितिसंहार कर्तारम् ईश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। मार्कण्डेयकृतं स्तोत्रं यः पठेच्च शिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचोरभयं क्वचित्। शतावर्तं प्रकर्तव्यं सङ्कटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकम्। मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्म मृत्युजरारोगै पीडितं कर्मबन्धनैः। तावत्स्तवद्गतः प्राणस्त्वच्युतोऽहं सदा मृड इति विज्ञापये देवेशं त्र्यम्बकाख्यमनुं जपेत्। नमः शिवाय साम्बाय हरये परमात्मने प्रणतक्लेशनाशाय योगिनां पतये नमः। अथ श्रीकपालीश्वर अष्टकम्। कपालिनामधेयकं कलापिपूरिधीश्वरं कलाधरार्धशेखरं करीन्द्रचर्मभूषितम्। कृपारसार्द्रलोचनं कुलाचलप्रपूजितं कुबेरमित्रमूर्जितं गणेशपूजितं भजे। भजे भुजङ्गभूषणं भवाब्धिभीतिभञ्जनं। भवोद्भवं भयापहं सुखप्रदं सुरेश्वरम्। रवीन्दुवहिनिलोचनं प्रमाधवार्चितं वरं ह्युमाधवं सुमाधवी सुभूषितं महागुरुम्। गुरुं गिरीन्द्रधन्विनं गुहप्रियं गुहाशयं गिरिप्रियं नगप्रिया समन्वितं वरप्रदम्। सुरप्रियं रविप्रभं सुरेन्द्रपूजितं प्रभं नरेन्द्रपीठदायकं नमाम्यहं महेश्वरम्। महेश्वरं सुरेश्वरं धनेश्वरप्रियेश्वरं वनेश्वरं विशुद्धचित्तवासिनं परात्परम्। प्रमत्तवेषधारिणं प्रकृष्टचित्स्वरूपिणं विरुद्धकर्मकारिणं सुशिक्षकं स्मराम्यहम्। स्मराम्यहं स्मरान्तकं मुरारिसेवताङ्घ्रिकं परारिनाशनक्षमं पुरारिरूपिणं शुभम्। स्फुरत्सहस्रभानुतुल्यतेजसं महोजसं सुचण्डिकेशपूजितं मृडं समाश्रये सदा। सदा प्रहर्षरूपिणं सतां प्रहर्षवर्षिणं भेदाविनाशकारणप्रमाणगोचरं परम्। मुदा प्रवर्तनर्तनं जगत्पवित्रकीर्तनं निदानमेकमद्भुतं नितान्तमाश्रये हयम्। अहं ममादिदूषणं महेन्द्ररत्नभूषणं महावृषेन्द्रवाहनं महेन्द्रभूषणान्वितम्। वृषाकपिस्वरूपिणं मृषापदार्थधारिणं मृकण्डुसूनुसंस्तुतं हये भीतिदं नमामि तम्। नमामि तं महामतिं नतिष्ठदानचक्षणं नतार्तिभञ्जनोद्धतं नगेन्द्रवासिनं विभुम्। अगेन्द्रजसमन्वितं मृगेन्द्रविक्रमान्वितं खगेन्द्रवाहनप्रियं सुखस्वरूपमव्ययम्। सुकल्पकाम्बिकापतिप्रियन्वितं मनोहरं सुगूढकाञ्चिरामकृष्णयोगिशिष्यसंस्तुतम्। महाप्रदोषपुण्यकालकीर्तनाच्छुभप्रदं भजामहे सदा मुदा कपालिमङ्गलाष्टकम्। कपालितुष्टिदायकं महापदीप्रपालकं त्वभीष्टसिद्धिदायकं विशिष्टमङ्गलाष्टकम्। पठेत् सकृत्सुभक्तितः कपालिसन्निधौ क्रमात् अवाप्य सर्वमायुरादिमोदते सुमङ्गलम्। इति श्रीकपालेश्वराष्टकं सम्पूर्णम्।